इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झाः आदौ मुख्य वार्ताः प्रधानमन्त्री नरेन्द्र मोदी अद्य कौशल शिक्षयोः माध्यमेन युवशक्तेः सदुपयोगः इत्येतस्मिन् विषये अर्थसंकल्पपत्रकानन्तरम् अन्तर्जालीयोपवेशनं सम्बोधयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य दिल्ल्याः तालकटोरा क्रीडा प्रांगणे बरीसु कन्नड दिमदिमावा इत्येतस्य सांस्कृतिकोत्सवस्य उद्घाटनं करिष्यति। जर्मनी देशस्य कुलाधिपतिः ओलाफ शोल्स अद्य द्विदिवसीय यात्रार्थं भारतं प्रति आगमिष्यति। अपि च क्रीडा वार्तासु महिला 20-प्रति-20 विश्व चषक क्रिकेट प्रतिस्पर्धायां दक्षिणाफ्रीका दलेन इंग्लैंड दलं पराभूय निर्णायक चक्रे प्रविष्टम्। अथ वार्ताः विस्तरेण प्रधानमन्त्री नरेन्द्र मोदी अद्य कौशल शिक्षयोः माध्यमेन युवशक्तेः सदुपयोगः इत्येतस्मिन् विषये अर्थसंकल्पपत्रकानन्तरम् अन्तर्जालीयोपवेशनं सम्बोधयिष्यति। इदम् उपवेशनं केन्द्रीये अर्थसंकल्पपत्रके घोषितानाम् उपक्रमाणां सुचारू कार्यान्वयनार्थं प्रशासनद्वारा आयोजितानां 12 अर्थसंकल्पपत्रकानन्तरम् अन्तर्जालीयोपवेशनश्रृंखलानां भागरूपेण वर्तते। केन्द्रीयार्थसंकल्पपत्रके 7 प्राथमिकताः सन्ति याः अमृतकालमाध्यमेन सप्तर्षिरूपेण कार्यं कुर्वन्ति। समावेशी विकासः प्रशासनस्य प्राथमिकतासु अन्यतमः वर्तते यस्मिन् शिक्षा कौशल विकासः च सम्मिलितौ स्तः। प्रधानमन्त्री नरेन्द्र मोदी अद्य दिल्ल्याः तालकटोरा क्रीडा प्रांगणे बरीसु कन्नड दिमदिमावा इत्येतस्य सांस्कृतिकोत्सवस्य उद्घाटनं करिष्यति। अस्मिन् अवसरे असौ एकां सभामपि सम्बोधयिष्यति। कर्णाटकस्य संस्कृतेः परम्परायाः च इतिहासम् आमानयितुं सांस्कृतिकोत्सवस्यास्य आयोजनं भवति। अयं प्रधानमन्त्रिणः एक भारतं श्रेष्ठ भारतम् इत्यस्य अन्तर्गतं वर्तते। स्वतन्त्रतायाः अमृत महोत्सवस्य तत्वावधाने आयोजितः अयम् उत्सवः सहस्रेभ्यः कलाकारेभ्यः नृत्य संगीत कविता नाटक चेत्यादि माध्यमेन कर्णाटकस्य सांस्कृतिकं रिक्थं प्रदर्शयितुम् अवसरं प्रदास्यति। नागालैण्ड मेघालय राज्ययोः विधानसभा निर्वाचनस्य प्रचाराय अद्य अन्तिमो दिवसो वर्तते। भाजपा दलस्य वरिष्ठ नेता प्रधानमन्त्री च नरेन्द्र मोदी नागालैण्ड मेघालययोः जनसभाः सम्बोधयिष्यति। अस्माकं वार्ताहरेण संसूचितं यत् सर्वैः प्रमुख राजनीतिक दलैः प्रचाराभियानं तीव्रीकृतम्। ह्यः मेघालयस्य पूर्वी गारो हिल्स जनपदस्य तुरा नगरे एकां जनसभां सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी मेघालयस्य जनेभ्यः राज्ये तीव्र विकासाय आश्वासितवान्। नागालैण्ड राज्येऽपि प्रचाराय अद्यैवास्ति अन्तिमो दिवसः। अत्र आहत्य 83 प्रत्याशिनः स्पर्धांगणे सन्ति। जर्मनी देशस्य कुलाधिपति ओलाफ शोल्स अद्य द्विदिवसीय यात्रार्थं भारतं प्रति आगमिष्यति। एतेन सह वरिष्ठाधिकारिणः एकं उच्चाधिकार प्राप्त व्यापारिक मण्डलं च आगमिष्यति। प्रातः राष्ट्रपति भवनस्य प्रांगणे ओलाफ शोल्स वर्यस्य स्वागतं भविष्यति। अनन्तरं प्रधानमन्त्री नरेन्द्र मोदी शोल्ज वर्येण साकं द्विपाक्षिक क्षेत्रीय वैश्विक प्रकरणेषु चर्चां करिष्यति। द्वौ नेतारौ द्वयोः पक्षयोः मुख्य कार्यकार्यधिकारिभिः व्यापारिक नेतृभिः सह संवादं करिष्यतः। अपि च क्रीडावार्तासु दक्षिणाफ्रीकायाः केपटाउन नगरस्य न्यूलैण्ड क्रीडांगणे समायोजिते द्वन्द्वे दक्षिणाफ्रीका दलेन इंग्लैण्ड दलं 6 धावनांकैः पराजितम्। इति वार्ताः।